श्री ब्रह्म संहिता। ईश्वरः परमः कृष्णः सच्चिदानंद विग्रह अनादिरादिर्गोविन्दः सर्वकारणकारणम्। ईश्वरः परमः कृष्णः सच्चिदानंद विग्रह अनादिरादिर्गोविन्दः सर्वकारणकारणम्। चिंतामणि प्रकर सद्मसुकल्पवृक्ष लक्षाकृतेषु सुरभिरभिपालयन्तम्। लक्ष्मी सहस्रशत संभ्रम सेव्यमानम् गोविंदमादिपुरुषं तमहं भजामि। वेणुं पनन्तमरविन्ददलायताक्षं बर्हावतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीय विशेषशोभं गोविंदमादिपुरुषं तमहं भजामि। आलोलचंद्रकलशद्वनमाल्यवंशी रत्नांगदं प्रणयकेलिकलाविलासं श्यामं त्रिभंगललितं नियतप्रकाशं गोविंदमादिपुरुषं तमहं भजामि। अंगानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनंदचिन्मय सदुज्ज्वल विग्रहस्य गोविंदमादिपुरुषं तमहं भजामि। अद्वैतमच्युतमनादिमनन्तरूपं आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तौ गोविंदमादिपुरुषं तमहं भजामि। अन्धास्तु कोटिशतवत्सरसम्प्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्प्रपदसीम्नि अविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि। यो कोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दन्तः अण्डान्तरस्तपरमानुचयान्तरस्तम् गोविंदमादिपुरुषं तमहं भजामि। यद्भावभावितधियो मनुजास्तथैव संप्राप्य रूपमहिमासनयान भूषाः सूक्ष्मयमेव नियमप्रदिदैस्तुवन्ति गोविंदमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसप्रतिभाविताभिः ताभिर्ययेव निजरूपतया कलाभिः गोलोक एव निवसति अखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाञ्जनच्छ्रितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिञ्च गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि। रामादिमूर्तिषु कला नियमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णस्वयं समभवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि। यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि। माया हि यस्य जगदण्डसितानि सूते त्रैगुण्यतद्विषयभेदवितायमानां सत्त्वावलम्बि परसत्त्वं विशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसात्मतया मनस्सु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्सजस्रं गोविन्दमादिपुरुषं तमहं भजामि। गोलोकनाम्नि निजधाम्नि तले च तस्य देवी महेश हरिधामनुतेषु तेषु ते प्रभावनिचया विहिताच्च येन गोविन्दमादिपुरुषं तमहं भजामि। वृष्टिस्थितिप्रलयसाधनशक्तिरेकां छायेव यस्य भुवनानि विभक्तिदुर्गाम् इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि।
क्षीरं यथा दधि विकार विशेष योगात् संजायते नहि ततः पृथगस्ति हेतो यस्यम्भुतामपि तथा समुपैति कार्याद् गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरेव हि दशान्तरमभ्युपेत्य दीपायते विवृतहेतु समानधर्मां यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्णवजले भजति स्म योगनिद्रामनन्तजगदण्डसरोमकूपः आधारसिद्धिमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिःश्वसितकालमथावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथाः विष्णुर्महान् स इह यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान् यथा स्म सकलेषु निजेषु तेजः स्वीयं कियत् प्रकटयत्यपि तद्वदत्रां ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिदाय कुम्भा द्वन्द्वे प्रणामसमये सगणाधिराजः विघ्नान् विहन्तमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुद्दिशश्च कालस्तदात्ममनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यञ्च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेषु सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजः यस्याज्ञया भ्रमति संहृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपापनिचयः श्रुतयस्तपांसि ब्रह्मादिकीटपदनावधयश्च दीवः यत्तत्तमात्रविभवप्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्रगोपमधवेन्द्रमहोस्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रणयाधिभीति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चिद्य तस्य सदृशीं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ताकान्तपरमपुरुषकल्पतरवो द्रुमा भूमिचिन्तामणिगणमयी तोयममृतम् श्रियकान्ताकान्तपरमपुरुषकल्पतरवो द्रुमा भूमिचिन्तामणिगणमयी तोयममृतम् कथा गानं नाट्यं गमनमपि वंशी प्रियसखी चिदानन्दं ज्योतिः परमपि तदा स्वास्थ्यमपि च स यत्र क्षीराब्धिः स्रवति सुरभिव्यच्च सुमहान् निमेषार्धाख्यो वा व्रजति न हि यत्रापि समयः भजे श्वेतद्वीपं तमहं इह गोलोकमिति यम् विदन्तस्ते सन्तः क्षितिविरलचाराः कतिपये।